इतः परम् अदाभ्य नामताधिकरणम् येष वै हविषा हविर्यजति योदाभ्यं गृहीत्वा इति वाक्यमस्ति। तत्र येष वै हविषा हविर्यजति हविषैव हविर्यजति अयं पुरुषः सोमेन सोमं यजति सोमः हविः देवतापि सोमः हविषा हविर्यजति तत्र एवं वदन्ति किल तत्र गणपति पूजायां गुडेन गणपतिं कृत्वा तद् एकदेशाय एव तस्मै निवेद्यते इति तथा कुर्वन्ति वा न कुर्वन्ति किल परिहासार्थम् उच्यते तद्वत् हविषा हविर्यजति इति अर्थवादवाक्यम् यः अदाभ्यं गृहीत्वा सोमाय यजते अदाभ्यग्रहणं कृत्वा यः सोमार्थं यजते तर्हि किं भवति सोमेन सोमः इष्टः अदाभ्यः नाम हिंसारहितः इत्यर्थः सोमस्य निष्पीडनं क्रियते चेत् हिंसा भवति सोमः एव सोमाय दीयते चेत् हिंसा न भवति किल अनन्तरम् अन्यद्वाक्यमस्ति परा वा एतस्यायुः प्राणयेति योगुंशं गृह्णाति अस्य पुरुषस्य आयुः प्राणः परायेति इति अन्वयः वर्धते इत्यर्थः तत्र प्राणः अस्य एतस्य यजमानस्य प्राणः किं करोति आयुः परैति आयुः अतिक्रम्य वर्धते आयुः अतिक्रम्य वर्तते आयुः अतिक्रम्य वर्तते चेत् वर्धते इत्यर्थः यावद्यस्मिन् शरीरे प्राणो वसति तावदायुः तत्र प्राणः किं करोति अधिककालं वर्तते चेत् अधिककालं प्राणः वर्तते चेत् आयुः अधिकं वर्तते अधिकं भवति इत्यर्थः अत्र स्वारस्यं पश्यन्तु शास्त्रकाराः वायुविशेषः एव प्राणः इति वदन्ति न वायुक्रिये पृथगुपदेशादि ब्रह्मसूत्रं वदति परन्तु लौकिकदृष्ट्यापि पश्यन्तु अयं वायुः अन्तः गच्छति तत्र स्थितिकाले प्राणः इति वदामः बहिरागच्छति चेत् प्राणः इति नाम नास्ति परन्तु अयं वायुः यदि अन्तः व्यवस्थितरूपेण न सञ्चरति व्यवस्थितरूपेण न सञ्चरति तर्हि किं कुर्मः अयं नास्ति इति वदामः व्यवस्थितरूपेण सञ्चरणम् अपेक्षितम् यदि मृत्युः भवति तदानीमपि बाह्यः वायुः अन्तः गच्छति परन्तु बहिर्नागच्छति व्यवस्थितसञ्चरणं नास्ति अत एव तत्र एकदिनं दिनद्वयं वा तथैव स्थाप्यते चेत् मोटा भवति किल अन्तः वायुरस्ति नास्ति इति न तस्य वायोः प्राणः इति नाम नास्ति व्यवस्थितसञ्चरणाभावात् अत्र हविः सोमः स एव देवता स एव द्रव्यमिति प्रथम अर्थवादस्य अर्थः प्राणः आयुर्मर्यादाम् अभिवर्धते मर्यादा नाम सीमा लोके अनतिलङ्घनीयां सीमां मर्यादाम् आचक्षते लोके वदन्ति किल अस्य मर्यादैव न ज्ञायते इति वदन्ति अनतिलङ्घनीया काचित् सीमा तां सीमां मर्यादा इति वदन्ति जनाः
प्राणः आयुर्मर्यादाम् अभिवर्धते अतिक्रम्य तिष्ठति इत्यर्थः वर्धयति इति नार्थः वर्धयति इति लभ्यते तत्र पूर्वपक्षी मन्यते तत्र न तावदत्र ग्रहणमेव ज्योतिष्टोम उद्देश्येन विधीयते इति अदाभ्यम् गृहीत्वा इति प्रथमतः अस्ति सोमयागोद्देश्येन अदाभ्यग्रहणम् विधीयते इति वक्तुम् न शक्यते ग्रहणम् बहु अदाभ्य ग्रहणं नाम हिंसारहितग्रहणम् इति व्याख्यानम् अस्तु तर्हि अगुंशुं गृह्णाति इत्यत्र अंशु नाम एकदेशः अंशु शब्दस्य निर्यासः इत्यर्थः तत्र सोमलता अस्ति किल सोमलतायाः निष्पीडनं क्रियते चेत् रसः आगच्छति प्रथमवारं निष्पीडनं कृत्वा सोमलता स्थाप्यते सा सोमलता निर्यासः इत्युच्यते एकवारं तु निष्पीडनं जातम् इदानीं तु सा लता तत्र शुद्धा नास्ति भाषान्तरे फ्रेश् इति वदन्ति किल नास्ति एकवारं जातम् अतः निर्यासः इत्युच्यते अत्र ग्रहणं ज्योतिष्टोमोद्देश्येन विधीयते इति वक्तुं न शक्यते कुतः न शक्यते इति चेत् ग्रहणं तावत् संस्कारः द्रव्यस्य ग्रहणं संस्कारः संस्कारस्य नामकरणं किमपि न भवति तत्र व्रीहीन् अवहन्ति इति उच्यते अवघातस्य कुत्रापि नाम उक्तं वा अवघातस्य नाम नास्ति अवघातः व्रीहि संस्कारः अवघातः व्रीहीणां संस्कारः तेन तण्डुलो भवति तद्वत् संस्काररूपस्य ग्रहणस्य अवघातादिवत् अंशु अदाभ्य नामभ्यां व्यवहारः कर्तुं न शक्यते किञ्च अदाभ्यं गृहीत्वा अंशुं गृह्णाति इति द्वितीयान्तत्वं वर्तते एवञ्च संस्कार्यत्वं यदि स्वीक्रियते अव्यभिचरितक्रतुसम्बन्धः नास्ति अनारभ्यश्रुतत्वात् अव्यभिचरितक्रतुसम्बन्धः अपेक्षितः कथम् यस्य पर्णमयी जुहुर्भवति इत्यत्र अनारभ्याधितत्वम् अस्ति केवलं प्रकरणं नास्ति तथापि जुह्वाः अव्यभिचरितक्रतुसम्बन्धः अस्ति जुहुः क्रतुं विना न भवति किल तद्वत् अव्यभिचरितक्रतुसम्बन्धः भवति कस्य अव्यभिचरितक्रतुसम्बन्धः भवति जुह्वाः अत्र तु तत्र संस्कारः क्रियते ग्रहणसंस्कारः क्रियते अगुंशोः क्रियते अदाभ्यस्य क्रियते तेन किम् अतः ग्रहणविधिः व्यर्थः ग्रहणं द्रव्योद्देशेन विधीयते चेत् तेन किम् अतः ये संस्कारश्चेत् उत्तरत्र उपयोगः भवेत् किल चेत् अतः द्रव्यदेवता विशिष्ट यागान्तरविधानमेव इदम् द्रव्यदेवता विशिष्ट यागान्तरम् अत्र विधीयते ज्ञातं वा अदाभ्यपदेन किम् उच्यते हिंसा अनर्ह सोमाख्यद्रव्यम् उच्यते उपांशपदेन च निर्यासद्रव्यम् उच्यते निर्यासो नाम एवमेव उक्तं किल सोमलतायाः प्रथमनिष्पीडनेन रसे गते या लता वर्तते अवशिष्टा सा द्वितीया च उभयत्र सत्तु न्यायेन इति द्वितीया कथं भवति
चेत् सत्तु न्यायेन सत्तून् जुहोति इत्यस्ति। तत्र सत्तूनां कथं संस्कार्यत्वम्? होमेन सत्तूनां संस्कार्यत्वं नास्ति। यतः सत्तवः नष्टाः भवन्ति, तेषाम् अन्यत्र उपयोगः न भविष्यति, संस्कारत्वं वक्तुं न शक्यते। अतः किमपि सत्तुभिर्जुहोति इत्युच्यते किल, तद्वत् अत्रापि अगुंशुना गृह्णाति अदाभ्येन गृह्णाति इति वक्तव्यम्। कर्मान्तरम् इत्युक्तौ कर्मान्तरम् यागान्तरम् इत्युक्तौ तर्हि किं कर्तव्यम्? देवतापेक्षिता किल। सोमाय स्वाहा इति एकत्र वाक्यमस्ति, अतः एकत्र सोमः, अन्यत्र प्रजापतये स्वाहा इति वाक्यमस्ति, अतः अन्यत्र प्रजापति। मन्त्रवर्णात् एकत्र सोमः अन्यत्र प्रजापति। गृह्णातिः इत्यस्ति किल, अदाभ्यम् गृहीत्वा सोमाय यजते इत्यस्ति। प्रथमस्थले गृहीत्वा इति अनुवादः यागविधिरेव अस्माभिरुच्यते, तर्हि गृहीत्वा इति कुतः उच्यते? यागे ग्रहणमपि अस्ति, यागे ग्रहणमपि अस्ति इति कृत्वा तत्र ग्रहणम् एकदेशानुद्यते, अवयुत्य अनुवादः इति वदन्ति। बहुनां सत्त्वे एकदेशस्य अनुवादः। सोमाय यजते इति यजुधातुः प्रत्यक्षं श्रुतः, अतः तत्र यागः लभ्यते। द्वितीये अगुंशुं गृह्णाति इत्यत्र ग्रहधातुः यागलक्षकः। अस्तु, इदानीं यागद्वयं लब्धम्। अस्य यागद्वयस्य किं प्रयोजनम् इति चेत् ज्योतिष्टोमाङ्गत्वम् स्वीक्रियते। तत्र तैत्तिरीये देवा वै यज्ञे कुर्वत तदसुरः कुर्वत ते देवा इति आरभ्य अदा छन्दागं श्रवणानि समस्थापयन् इत्यस्ति। षष्ठकाण्डे षष्ठप्रपाठके नवम अनुवाकः अयम्। नवम अनुवाके अदाभ्यः वर्तते। तथैव देवा वै प्रवाह गृहाण गृह्णत स एतं प्रजापतिरगुंशमपश्यत् इति दशमे अनुवाके अस्ति। षष्ठकाण्डे षष्ठप्रपाठके तत्र किम् उच्यते? प्रभावल्यां लिखितं पश्यन्तु। तैत्तिरीयाणां षष्ठे प्रपाठके षष्ठे काण्डे आम्नातं वाक्यद्वयं तस्मादित्यर्थः। मया अनुवाकः उक्तः। एकः दशमः अनुवाकः, अपरः भवति एकादश नवमः अनुवाकः इति। तथा च किं भवति, सोमयागविषये एव तत्सर्वं वर्तते। षष्ठकाण्डः सर्वोऽपि सोमयागविषये एव वर्तते। प्राकरणिक एतत् समानजातीय तैत्तिरीय शाखास्थवचनम् तत्र अदाभ्ये छन्दागं समनानि समस्थापयन् इत्यस्ति। तत्रैव दशम अनुवाके अगुंशं गृह्णाति अगुंशुम् अपश्यत् इत्यस्ति। अतः वाक्यं समानजातीयं वर्तते इति कृत्वा ज्योतिष्टोमाङ्गत्वं वक्तव्यम् इति पूर्वपक्षः। अदाभ्य शब्दः नामधेयम् इति अत्र सिद्धान्तः उच्यते। यः पूर्वपक्षः आसीत् अदाभ्यं गृहीत्वा सोमाय यजते इत्यत्र अगुंशुं गृह्णाति इत्यत्र च यागद्वयं विधीयते। इदञ्च यागद्वयं
ज्योतिष्टोमस्य अंगम इति पूर्वपक्षः वृत्तः। सिद्धान्तः उच्यते गृह्णतौ यागलक्षणायां प्रमाणाभावात् इति। गुंशुं गृह्णाति इत्यत्र गृह्णतेः यागे लक्षणा इत्युक्तम्। प्रथमस्थले गृहीत्वा इत्यत्र गृह्णतिः अनुवादः इति च उक्तम्। तत्र दोषः उच्यते गृह्णतेः यागलक्षणायां प्रमाणं नास्ति इति एको दोषः। अस्तु, द्वितीयवाक्ये गृह्णतेः यागलक्षणा अप्रामाणिकी, प्रथमवाक्ये गृह्णतेः यागलक्षणा नोक्ता किल। गृहीत्वा सोमाय यजते इत्यत्र तत्र यजि धातुरेव वर्तते। इति चेत् तत्र वदति तत्र गुणसंक्रांतशक्तिना विधिना ग्रहणस्त्रीय विधेयत्वावगमात् इति। पश्यन्तु, भावार्थाधिकरण न्यायेन भावार्थः एव विधेयः भवति। भावः एव विधेयः भवति। भावो नाम धात्वर्थः। धात्वर्थ एव सर्वत्र विधेयो भवति। परन्तु विधिशक्तिः धात्वर्थस्य प्राप्तत्वे गुणे संक्रामति, दध्ना जुहोति। तत्र हूधात्वर्थः न विधीयते। अग्निहोत्रं जुहोति इत्यनेन होमस्य प्राप्तत्वात् विधिशक्तिः कुत्र संक्रामति? दध्नि संक्रामति। होमस्य विधेयत्वाभावात् पदान्तरार्थः दधि विधीयते इत्युच्यते। तद्वत् प्रकृतेऽपि एष वै हविषा हविर्यजति यः अदाभ्यं गृहीत्वा सोमा यजते इत्यत्र यजते इत्यनेन पूर्वपक्षी उक्तवान् नूतनः यागः इति। सिद्धान्ती वदति यजते इत्यनेन ज्योतिष्टोमयागः उच्यते। तस्य तु विहितत्वात् पूर्वमेव सोमेन यजेत इति वाक्येन विहितत्वात् विधिशक्तिः ग्रहणे संक्रामति। तथा च अदाभ्यं गृहीत्वा सोमाय यजते इत्यत्र अदाभ्य सम्यकं ग्रहणं विधीयते। अगुंशं गृह्णाति इत्यत्र अंशु सम्यकं ग्रहणं विधीयते इति एकः पक्षः। अथवा उक्त सम्यक द्रव्य संस्कारकत्वेन वा ग्रहणं विधीयते। यत्ते सोमादाभ्यं नाम जागृवि इति मंत्रवर्णः वर्तते। तत्र अदाभ्य शब्दः सोमद्रव्य परतया प्रयुक्तः वर्तते। अदाभ्य शब्दः सोमद्रव्य परतया प्रयुक्तश्चेत्
तर्हि अदाभ्य शब्देन सोमद्रव्यमेव स्वीकर्तव्यम्। तच्च सोमद्रव्यम् ग्रहणेन संस्क्रियते। उक्तसंज्ञकम् द्रव्यम् सोमद्रव्यम् अगुंशुम् इत्यत्र वीर्यासः विवक्षितः। तत्संस्कारकत्वेन ग्रहणम् विधीयते इति। ग्रहणस्यैव अदाभ्य अगुंशु पदेन कथनम् इति प्रथमपक्षः। अदाभ्य शब्देन सोमद्रव्यम् मन्त्रवर्णात्, अंशुपदेन वीर्यासः लतायाः निष्कासानन्तरम् प्रथमनिष्कासानन्तरम् यः अवशिष्टो भागः सः ग्रहणेन संस्क्रियते। तद्द्रव्य संस्कारकत्वेन ग्रहणं विधीयते। उभयत्रापि ग्रहणस्य विधिः पक्षद्वये। पूर्वपक्षिणा सत्तुन्यायः उक्तः। सत्तून् जुहोति इत्यत्र होमेन सत्तुषु कोऽपि संस्कारः न भवति, सत्तवस्तु नष्टा भवेयुः। अतः उत्तरत्र सत्तूना उपयोगः न भवति इति सत्तुभिः इति परिवर्तनं क्रियते। अदृष्टार्थम् सत्तुकर्णकः होमः विधीयते इति सिद्धान्तः वर्तते। अयमेव सत्तुन्यायः। सत्तुन्यायेन अगुंशुम् गृह्णाति इत्यत्र अगुंशुना गृह्णाति इति विनियोगभङ्गः कर्तव्यः पूर्वपक्षे। सोऽपि न कल्प्यते सिद्धान्ते। द्वितीयायाः विनियोगभङ्गो नाम द्वितीयायाः कर्मत्वेन यः विनियोगः, द्वितीयायाः स्वार्थस्य कर्मत्वेन यः विनियोगः, तस्य भङ्गः पूर्वपक्षिमते भवति, सिद्धान्ते न भवति। तत्र देवता का ग्रहणस्य इति चेत् सोमरूपा आद्यवाक्ये उक्ता। एवञ्च देवता विशिष्टं ग्रहणमेव प्रथमवाक्ये विधीयते। द्वितीये तु अगुंशं गृह्णाति इत्यत्र उपयामगृहीतोऽसि प्रजापते त्वजुष्टं गृह्णामि इति मन्त्रवर्णाङ्गतया देवता प्राप्तिः। मन्त्रवर्णात् ग्रहणाङ्गतया देवता प्राप्तिः द्रष्टव्या। उपयामगृहीतोऽसि प्रजापते त्वजुष्टं गृह्णामि इति वाक्यं तैत्तरीये तत्र वर्तते। इदं वाक्यं तृतीय पंचमे वर्तमानं वाक्यं स्वीक्रियते। तत्र ग्रहाणां विषये निर्देशः वर्तते। तथा च प्रजापतिः देवता भवति अगुंशुग्रहे। होममन्त्रस्तु उत्तरभावि यागोपकारकत्वमादाय नेयः इत्यस्ति। तत्र प्रश्नः यत्ते सोमादाभ्यं नाम जागृवि तस्मै ते सोमाय स्वाहा इति मन्त्रः, प्रजापतये स्वाहा इति मन्त्रश्च वर्तते।
इमौ मंत्रौ होमीय देवता लिंगतया उपयुज्यते। होमे सोम प्रजापतिश्च देवता इति अनेन मंत्रेण लभ्यते। ग्रहणे अयं मंत्र कथं संभवति? स्वाहा इत्यस्ति किल, स्वाहाकारेण होमः किल ज्ञायते, तर्हि होमे सोमः प्रजापतिश्च देवतात्वेन लभ्यते। अनेन मंत्रवर्णेन ग्रहणांगतया देवता कथं वक्तुं शक्यते इति प्रश्नः। इयं देवता ग्रहणे विधीयमाना। यत्ते सोमादाभ्यन्नाम जागृवी इत्यस्ति। तत्र ग्रहणे इयं देवता अस्ति। प्रसंगेन भावी यागोपकारिणी इयं देवता भवति। प्रसंगो नाम अन्यतः प्रयुक्त उपकारतः तदनुष्ठानम्। अन्यतः कर्मणः उपकारः लब्धश्चेत् तस्य पुनः अनुष्ठानं न क्रियते। उदाहरणं तु 12ध्याये प्रसंगाध्याये उच्यते पशुपुरोडाश विषये। पशुपुरोडाश न्यायः इत्युच्यते। सोमयागे अग्निशोमीय पशुः अस्ति, प्रधानपशुः। तत्र प्रयाजाः कर्तव्याः। 11 प्रयाजानि यजति इति वाक्यमस्ति। प्रयाजाः कर्तव्याश्चेत् तत्र पश्वर्थं पुरोडाशयागोऽप्यस्ति। पुरोडाशयागो नाम इष्टिदेव। इष्टौ प्रयाजा कर्तव्या किल, कर्तव्या एव। तर्हि किं कर्तव्यम् इति चेत् पश्वर्थं ये प्रयाजाः अनुष्ठिताः तैरेव उपकारसम्भवे पुनः पुरोडाशार्थं प्रयाज अनुष्ठानं नास्ति। अयमेव प्रसंगः इत्युच्यते। ग्रहणार्थं विधीयमाना देवता प्रसंगेन यागस्यापि उपकारं करोति। देवता विशिष्ट ग्रहणद्वयम् इदानीम् आगतम्। सोमदेवता विशिष्ट ग्रहणम्, अदाभ्य ग्रहणम्। प्रजापति देवता विशिष्ट ग्रहणम्, अगुंशित ग्रहणम् इति। तयोः ग्रहणयोः प्रकरणेन ज्योतिष्टोमाङ्गत्वं संभवति। प्रकरणेन ज्योतिष्टोमाङ्गत्वं संभवति चेत् प्राकरणिकवाक्येन ज्योतिष्टोमाङ्गत्वस्य तदुपपाद्यत्वस्य च बोधः इति उक्तम्। इदं प्राकरणिकवाक्यम्। प्राकरणिकवाक्येन ज्योतिष्टोमाङ्गत्वं लभ्यते। देवता वैशिष्ट्यं तावत् तद् उपपाद्यं भवति। नाम ग्रहणे देवता वैशिष्ट्यम् उपपाद्यं भवति। प्रश्नः
प्राकरणिकवाक्येन अस्य ज्योतिष्ठोमाङ्गत्वं लब्धम्। प्राकरणिकवाक्यं नाम इदमेव वाक्यद्वयं प्रकरणे पठितम्। तेन ज्योतिष्ठोमाङ्गत्वं लब्धम्। ज्योतिष्ठोमाङ्गत्वं लब्धं चेत् अन्यदपि प्रयोजनं लभ्यते। इदं ग्रहणद्वयं यागरूपं नास्ति, देवता संबंध अर्हं नास्ति। यागे एव देवता संबंधः अपेक्षितः। तर्हि देवता वैशिष्ट्यं विधीयते चेदपि अनुपपन्नम् इति प्रश्नः। तत्र समाधानं वदति अत्र सिद्धान्तः उच्यते देवता वैशिष्ट्यम् उपपाद्यं भवति प्राकरणिकवाक्येन तद् उपपाद्यते। कथम् इति चेत् ग्रहणस्य देवतापेक्षा नास्ति, यागस्य हि देवतापेक्षा वर्तते इति प्रष्टुः आशयः। समाधानं किं भवति? प्राकरणिकवाक्यद्वयम् आदाभ्यं गृहीत्वा अंशं गृहीत्वा इति वाक्यद्वयम्। तत् वाक्यद्वयम् ग्रहणयोः प्रकरणात् ज्योतिष्ठोमाङ्गत्वं प्रापयति। तत् वाक्यद्वयम् ग्रहणे देवता वैशिष्ट्यमपि सम्पादयति। तदुपपाद्यत्वस्य प्राकरणिकवाक्येन उपपाद्यत्वस्य इत्यर्थः। अथवा तन्निष्ठ उपपाद्यत्वस्य देवता वैशिष्ट्यनिष्ठ उपपाद्यत्वस्य इत्यपि वा अर्थः। देवता वैशिष्ट्यं प्राकरणिकवाक्येन ग्रहणे संभवति। कथम् इति चेत् अस्मिन् प्रकरणे देवता उक्ता इति कृत्वा ग्रहणे देवता सम्बन्धः यागद्वारा भवतीति प्रतिपादयति इत्यर्थः। सारमिदमेव साक्षात् ग्रहणे देवता सम्बन्धः नापेक्षितश्चेदपि यागाङ्गे ग्रहणे देवतायाः शब्दरूपायाः उच्चारणं भवतीति कृत्वा देवतायाः ग्रहणसम्बन्धः भवति। नाम ग्रहणं प्रति देवतायाः सम्बन्धश्च ग्रहणाङ्गक याग उपकारक ग्रहणकालीन उच्चारण कर्मत्वस्य देवतायां सत्वात् भवति इति अभिप्रायः। तत्र प्रयोजनमुच्यते पूर्वपक्षे एतद्वाक्यविहित यागद्वयं ज्योतिष्ठोमाङ्गम् इत्युक्तम्। नित्यकर्मणि अंगेषु यथाशक्ति न्यायः, यथाशक्ति अंगानुष्ठानं कर्तव्यम्। तर्हि इदं यागद्वयम् अशक्तौ त्यक्तुं शक्यते पूर्वपक्षे। तावता कर्मवैगुण्यं नास्ति। सिद्धान्ते तु
इदं ग्रहणद्वयं प्रधानं भवति। इति कृत्वा न त्यागः ग्रहणमेव विधीयते इति सिद्धान्ते किं भवति ग्रहणद्वयमपि प्रधानं जातम्। प्रधानं जातं चेत् ज्योतिष्टोमे कथं भवति अभ्यासः इति किञ्चित् नाम वर्तते। ज्योतिष्टोमस्तावत् कर्माभ्यासरूपः। ज्योतिष्टोम इति एको यागः नास्ति, कर्माभ्यासरूपः। धाराग्रहाः वर्तन्ते, अधाराग्रहाः सन्ति, अन्ये च ग्रहाः सन्ति। एवं ग्रहणं कृत्वा किं कर्तव्यम्? पृथक् पृथक् यागः कर्तव्यः। ऐन्द्रवायवं गृह्णाति इत्युक्तौ इन्द्रवायुभ्याम् एको यागः कर्तव्यः। मैत्रावरुणं गृह्णाति मित्रावरुणाभ्याम् यागः कर्तव्यः। एवञ्च सर्वेपि प्रधानभूताः इति कृत्वा अगुंशुग्रहणम् अदाभ्यग्रहणम् इत्यस्ति। तत्र तु यागद्वयं प्रधानमेव जातम्। अंगेषु यथाशक्ति न्यायः वर्तते, प्रधाने यथाशक्ति न्यायः नास्ति। प्रधाने अस्य शक्तिर्नास्ति, न कर्तव्ये एव प्रधानयागः। इष्टिः कर्तव्या वर्तते। प्रति पक्षम् इष्टिः कर्तव्या। इष्टिस्तु प्रधानयागः। तत्र कस्यचित् शक्तिर्नास्ति, सः यजमानेन वक्तव्यं मन्त्रं वक्तुं न शक्नोति, तर्हि किं करोति? इष्टि तेन न कर्तव्या। परन्तु सः यदि ईषत् पङ्गुः भवति, विष्णुक्रमान् क्रमते कर्तुं न शक्नोति, विष्णुक्रमान् क्रमते इत्यस्ति, क्रमणं कर्तुं न शक्नोति, अथवा सः अन्धो भवति, आज्यावेक्षणं कर्तुं न शक्नोति चेदपि न दोषः। नित्यकर्मसु अंगेषु यथाशक्ति न्यायः, काम्यकर्मसु अंगेषु यथाशक्ति न्यायः नास्ति। प्रधानस्य काम्यत्वात् तदिकम् उक्तमस्ति। एवञ्च तदुपपाद्यत्वस्य च बोधोपत्तेः इत्यत्र ज्योतिष्टोम तच्छब्देन ग्रहणं ग्राह्यं वा वाक्यं ग्राह्यं वा इति चेत् अन्ते वदामि तदुपपाद्यत्वस्य इत्यत्र तच्छब्देन ज्योतिष्टोमाङ्गत्वं ग्राह्यम्। ज्योतिष्टोमाङ्गत्वेन उपपाद्यत्वं यत् देवता वैशिष्ट्यं, ज्योतिष्टोमेन उपपाद्यत्वं देवता वैशिष्ट्यस्य वर्तते।